आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिम् सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम्। दधिशङ्खतुषाराभम् क्षीरार्णवसमुद्भवम् नमामि शशिनम् सोमम् शम्भोर्मकुटभूषणम्। धरणीगर्भसम्भूतम् विद्युत्कान्तिसमप्रभम् कुमारम् शक्तिहस्तम् तम् मङ्गलम् प्रणमाम्यहम्। प्रियङ्गुकणिकाश्यामम् रूपेणाप्रतिमम् बुधम् सौम्यम् सौम्यगुणोपेतम् तम् बुधम् प्रणमाम्यहम्। देवानाम् च ऋषीणाम् च गुरुम् काञ्चनसन्निभम् बुद्धिमन्तम् त्रिलोकेशम् तम् नमामि बृहस्पतिम्। हिमकुन्दमुनालाभम् दैत्यानाम् परमम् गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम्। नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तम् नमामि शनैश्चरम्। अर्धकायम् महावीर्यम् चन्द्रादित्यविमर्दनम् सिंहिकागर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् तम् केतुम् प्रणमाम्यहम्। इति व्यासमुखोद्गीतम् यः पठेत्सु समाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारीनुपाणाम् च भवेद् दुष्स्वप्ननाशनम्।